दयामया श्री दत्तात्रेया ज्ञानं भक्तिं सेवां देहि। दयामया श्री दत्तात्रेया ज्ञानं भक्तिं सेवां देहि। ज्ञाता जीवो देवो न खलु परा प्रकृतिरिति गीयते किल। ज्ञाता जीवो देवो न खलु परा प्रकृतिरिति गीयते किल। दयामया श्री दत्तात्रेया ज्ञानं भक्तिं सेवां देहि। दयामया श्री दत्तात्रेया ज्ञानं भक्तिं सेवां देहि। ज्ञानं मार्गो ज्ञान भक्त्या कर्म च फलित त्यागो भवति। ज्ञानं मार्गो ज्ञान भक्त्या कर्म च फलित त्यागो भवति। दयामया श्री दत्तात्रेया ज्ञानं भक्तिं सेवां देहि। दयामया श्री दत्तात्रेया ज्ञानं भक्तिं सेवां देहि। ज्ञेयमनूह्यं सोपाधिकं तु सेव्यं नृणां नरावतारि। ज्ञेयमनूह्यं सोपाधिकं तु सेव्यं नृणां नरावतारि। दयामया श्री दत्तात्रेया ज्ञानं भक्तिं सेवां देहि। दयामया श्री दत्तात्रेया ज्ञानं भक्तिं सेवां देहि। ज्ञानं भक्तिं सेवां देहि। ज्ञानं भक्तिं सेवां देहि। Lord Krishna says in the Bhagavad Gita that propagating divine spiritual knowledge pleases the Lord greatly. Jnana yajnena tenaham. Spiritual knowledge brings about permanent harmony and peace in the world. So join us in sharing this universal divine knowledge of Lord Datta and earn the highest grace of God.